द्वितीय परार्धे वराह क्षेत्रे वेंकटाचले श्री श्रीनिवास स्वामिनः दिव्य सन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चांद्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अस्यां शुभतिथौ मम ఇప్పుడు మీ యొక్క గోత్రం చెప్పుకోవాలి, మీ యొక్క పేరు చెప్పుకోవాలి, ధర్మపత్ని పేరు చెప్పుకోవాలి, మీ యొక్క పిల్లల పేర్లు కుటుంబ సభ్యుల పేర్లు సహా కుటుంబంగా చెప్పుకోవాలి. మీ యొక్క కోరికలను ప్రార్థనలు స్వామివారికి విన్నవించవలసినది. సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ सिद्ध्यर्थम धर्मार्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम सत्संतान सौभाग्य सिद्ध्यर्थम राजद्वारे सर्वकार्य आनुकूल्य सिद्ध्यर्थम श्री श्रीनिवास स्वामिनः करुणा कटाक्ष वीक्षण परिपूर्ण सिद्ध्यर्थम लोकक्षेमार्थम कल्याणोत्सवम श्रीवैखानस दिव्य आगमोक्त प्रकारेण अहम आचार्य मुखेन कारयिष्ये सर्वं श्री श्रीनिवासार्पितमस्तु. नमसो मदत्या मित्रं देवं मित्रधेयन्नोऽस्तु अनुराधान्यमुषा वर्धयन्तः सदन्ति वेमजरदश्च वीराः
इदं ब्रह्म पुनीमहे ब्रह्मा पुनातु निर्वमग्नसिन्धुर्नित्यलक्ष्मी समेतो निखिलनिगमवेद्यो निस्तुलो वेङ्कटेशः निजचरणजमर्त्यासक्तभक्तौ गरक्षे यवतु हृदये मे स्वाङ्ग्रभक्तिन् विदन्वन् शुक्लां वरदं विष्णुं चतुर्वर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत् तदेव लग्नं सुदनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे ते कृगं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पादो धनुर्धरः तत्र श्री वृजयोर्भवति ध्रुवाणी धर्मधर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन् नित्यं प्रजापि शरणं हरिं लाभस्तेषां जगस्तेषां कुतस्तेषां पराभवः येषामिन्दे ऊर्ध्वस्यामो ऊर्ध्वगस्तो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूजो भूयो नमाम्यहं प्राणानायं च ओं भूः अद्य मया पूर्वोक्त एवं गुणविजयजन्मिट्टायामस्यां सुपतितो अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे वृषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूमिनीलासमेत श्री श्रीनिवासस्वामिनः वैवाह्योत्सकन्माङ्गं शुद्धिपुण्यावाचनं करिष्ये यादो निर्विघ्नेन प्रथमावाप्त्यर्थं विश्वक्षेणाराधनं करिष्ये ततः कलशाराधनं करिष्ये दारासुप्तसमानसेषु सरच्चरित्र परिपूरितेषु अवामिखण्डं प्रतिपादयिष्ये कृणोमि दत्ताकं सुचरकं सुचर्म इदमापशिवाशुपदमाच्यांताच्यांततमाशुभाशुपदमा पूता पूततमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः एते शतं वृणये सहस्रं जग्नियाः पाशावितताः पुरुत्राः तेभ्यो नगेन्द्रस्य विदोदविष्णुरुष्मे देवा मुञ्चन्तमृतस्वस्य वोम्बो वृणमावाहयामि प्रजेतसमावाहयामि रक्तामृतमावाहयामि जातिस्पतिमावाहयामि वरुणाय नमः इदमासनम् वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि वरुणाय नमः आचमनीं समर्पयामि वरुणाय नमः पुण्यपुष्पैः पूजयामि वरुणाय नमः गुलोपहार निवेदयामि ताम्बूलं समर्पयामि वरुणाय नमः सर्वोपचारान् समर्पयामि सुप्रीतस्य प्रसन्नो वरदो भवतु ओमाग्ने ज्योतिस्मात् तदामहे त्वा विश्वे जदात्मन्महितो न शम्भोः वैराजन्ते सुखदन्निदत्तां प्रैषामदेशो विबुधानामनातिः यामे सत्तान्ननिदान् ददातु वोम्बु विश्वक्षेणमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तद्दक्षिणे सूत्रवतीमावाहयामि वामे जयामावाहयामि विश्वक्षेणाय नमः इदमासनम् विश्वक्षेणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्षेणाय नमः पुण्यपुष्पैः पूजयामि विश्वक्षेणाय नमः गुलोपहार निवेदयामि ताम्बूलं समर्पयामि विश्वक्षेणाय नमः सर्वोपचारान् समर्पयामि सुप्रीतः सुप्रसन्नो वरदो भवतु भवत्प्रणज्ञः सुमन्याहं करोमि कृष्मा सुस्तुतः प्रोक्तितमस्तु अस्तु प्रजापति प्रयदां प्रयदां प्रजापतिः शाम्यन्तु गौराणि शाम्यन्तु पापानि शाम्यन्त्वा गीतयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्तु गौराणि शाम्यन्तु पापानि शाम्यन्त्वा गीतयः शुभानि वर्धन्तां वर्धतां शुभानि शाम्यन्तु गौराणि शाम्यन्तु पापानि शाम्यन्त्वा गीतयः शुभानि वर्धन्तां वर्धतां शुभानि ओं मतो देवावन्दनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रयधानदेवदं समूढमस्य भागं सुरेन्द्रेण बुधा विचक्रमे विष्णुर्गोपादाब्जः ततो धर्माणि धारयन् विष्णो कर्माणि पस्कतयतो वृतानि पस्पते इन्द्रत्वयुद्धस्सका तद्विष्णो परमं पदकं तदा पश्यन्ति सूर्यः दिवेव चक्षुरादतं तद्विप्राशो विपञ्चवोजा कृमाकं सस्यमिन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणतस्तुरस्य द्रविणोदातनरस्य प्रियं तद् द्रविणोदा वीरवदेमषन्नो द्रविणोदारासदे दीर्घमाजः सुविदा पश्चात् सुविदा पुरस्तात् सविदा धरातात् सविदा धरातात् सविदानस्वतु सर्वदादिं सविदानो राजदां दीर्घमायुः भद्रं कर्णे विष्णुयाम देवा भद्रं पश्ये माक्षभिर्जत्राः स्त्रैरङ्गैः सुष्ठुभागं तत्तनो बिर्विषेम देवहितं जदायुः शतमिन्नजरदोऽन्ति देवायत्राणश्चक्राचरसन्तनूनां पुत्रासो यत्र पितरो भवन्ति मानो मध्यारीनुषिता युद्गन्तोः आदितिर्जोरतिरन्तरिक्षम् आदितिर्माताश्च पिता च पुत्रः श्वे देवादितिः पञ्चजातादितिर्जातमतिर्जनित्वम् यत्पुण्यन्नक्षत्रं तद्भट्कुर्वेदोपभ्युषं यदा वै सूर्य उदेति अदनक्षत्रं येति यावत् तत्र सूर्यो गच्छेत्
यत्र गण्यं पश्येत् तावत् कुर्वेत् कार्ये स्यात् पुण्याः एव कुरुते प्राणानायं यास्यां तु श्री श्रीनिवासस्वामिनः पुण्यां कर्म सुष्ठुं ब्रह्मन्तो कर्मणे स्वस्ते पुण्यां वृद्धिं ब्रह्मन्तो कर्मरुद्यता वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोष्टामयोपस्थानवोर्जेतदातन महेरना चक्षुषे योपस्वदमोरदस्तस्य वाजयते अनः उषतेन व मातरः तस्मारङ्गमामोजश्चक्षुजा यजन्वदा आपो जलयदाचनः दिविश्रेष्वान्तरिक्षे तस्मात् पृथिव्या सम्भव ब्रह्मवक्षसमसि ब्रह्मवक्षसायत्वा पवमानस्तु वर्जनः पवित्रेण विजर्षणिः यः पोदास पुनातुमा पुनन्तुमा देवजनाः पुनन्तु मनवोदिया पुनन्तु विश्व आयुवः जातवेद पवित्रवद पवित्रेण पुनाहि मां शुक्रेण देवदीद्यत अग्ने कृत्वा कृतो कुम्रण यट्टे पवित्रमक्षसि अग्ने विदनमन्तराः ब्रह्मतेन पुनीमहे उपाभ्यान् देवसवितः पवित्रेण सवेन च यः पावमाने रज्येते ऋषभिः समृद्धकं रथं तस्मै सरस्वती गृहे क्षीरकं दर्पिर्मदोदकं पावमाने स्वस्तयनीः सुतगायकृतश्च्युतः ऋषभिः समृद्धोर्जः ब्राह्मणेषु मृदकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तुम प्राजापत्यं पवित्रो शतोद्यामकं जरण्मयो तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्द्रस्य नेते सोमा पुनातो सोमस्वस्यावरुणः समीत्या इमो राजा प्रविणापि पुनातुमा जातवेदा मूर्जयन्त्या पुनातो तत्संयोरावृणेमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु वेषुजं सन्नो अस्तद्विपदे सञ्चतुष्पदे ओम शांति शांति शांति। प्राच्यां दिशु देवार्त्विजो मार्जयन्तां दक्षिणायां दिशमासाः पितरो मार्जयन्तां प्रतीच्यां दिशगृहाः पशवो मार्जयन्तां उदेत्यां दिश्या बवोषधयो वनस्पतयो मार्जयन्तां ऊर्ध्वाजां दिशि यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्तां मदोदरादरैर्नागेभ्यो मार्जयन्तां वास्तोऽष्पदे प्रजजानि हस्मान् स्वावेशो हणमेवोपमानः नृत्यन्योणं प्रतदन्नोचितस्वासन्नयेद्विपदे चतुष्पदे अमीवः वास्तोऽष्पदे विश्वारूपाण्यावसन् स्वकासुसे वजेदिनः वरुणाय नमः विश्वक्षेणाय नमः पुनर्पाद्यर्घ्याचमनं समर्पयामि वरुणाय नमः विश्वक्षेणाय नमः सर्वोपचारान् समर्पयामि दासकमदास्थानं प्रतिष्ठापयामि शोभनार्थं क्षेमाय पुनरागमनाय च
रक्षाबंधन पूजां च करिष्ये सन्नो निदत्तान् तवसो निदत्तान् ओं शेषमावाहयामि नागराजमावाहयामि सहस्रशीर्षमावाहयामि अनन्तमावाहयामि शेषाय नमः इदमासनं शेषाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि शेषाय नमः पुण्यपुष्पैः पूजयामि शेषाय नमः गुलोपहार निवेदयामि ताम्बूलं समर्पयामि शेषाय नमः सर्वोपचारान् समर्पयामि ओं स्वस्ति नो मिमीतामश्विनामक स्वस्ति देव्यदित नर्वणः स्वस्ति भूषासुरो ददातुः स्वस्ति द्यावा पृथिवे सुचेतुनां स्वस्तये वायुरुपप्रवामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तयादित्यासो भवन्तः विश्वे देवानो अद्या स्वस्तये वैश्वानरो उदरग्निः स्वस्तये देवावद्ब्रुवस्वस्तये स्वस्ति नो रुद्रपार्थं वसः स्वस्ति मित्रावरुणा स्वस्ति भद्रे रेवते स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अतिथे कृते स्वस्ति नन्त्राक्षमरिष्टने महद्भूतं वायुतं देवतानां ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं तारयतां ध्रुवं शुभगुं शुभम्
यपदेवरजोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य श्री भूमिनीला समेत श्री श्रीनिवास स्वामिनः वैवाहिकोत्सकन्माङ्गम् उपासनाख्यो आकारकर्म करिष्ये एतान्मिन्द्रज्ञालयं प्रोक्ष्य एतान्मिन्द्रं स्तवां शुद्धं शुद्धेन साम्ना शुद्धैरुद्धैर्वा वृद्वांसं शुद्ध आशैर्वा ममक्तु इन्द्रशुद्धानागे शुद्धशुद्धाभिरोधभिः मयि देवान्द्रविणमाय जनता मय्यासेरस्तु मयि देवहूतिः होतारावणचिन्त पूर्वेरिट्ट श्यामतनुपा सुवीराः उद्धन्यमानमस्यामेद्यपात्मानं यजमानस्य हन्तु शिवानः सन्तु पृथिवे तन्नो शाता पृथिवे तोकशाता पूतह्यतनेन सौम्या कृणुद्वकं रसना होतविकं तद् तत्सवितुर्वरेण्यं वर्गो देवस्य धीमहि द्विजो न प्रचोदयात् कृणे पितॄनावाहयामि रेखाया स्कन्दमावाहयामि रेखा गायत्र्याः प्रोक्ष्य जातवेदो अग्निं गृहीत्वा जातवेदो भुवनस्यरेदो गणञ्चदवक्षयज्ञते अग्निमस्तत्तादिदहव्यगो समे गर्भाजन्योमजोभोः कृतप्रदेक कृतयोनिरग्ने कृतसमिद्यो कृतमस्यान्नं कृतं प्रपंसरिजायक्ष देवान् आजुर्दाग्ने हविजाजुषाण कृतप्रदेक कृतयोनिरेदे तत्सवितुर्वरेण्यं वर्गो देवस्य धीमहि द्विजायो न प्रचोदयात् अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवतविदप्रशुभा ॐ ब्रह्मजज्ञानं प्रथमं पुरस्तात् विधेमदस्रुचो वेनावः स बुद्धिया उपवास्य विष्टा सदस्तयोनिपतदस्तु विवहा ॐ भू ब्रह्माणमावाहयामि प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि ब्रह्मणे नमः इदमासनं सोमो देनकं सोमोर्वन्तमाटकं सोमो वीरङ्कर्मण्यं ददातु साधन्यं विदत्तकं तपेदं पितुश्रवणं यो ददातु तस्मै ॐ भू सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमाय नमः इदमासनं ब्रह्मसोमाय नमः वाद्यर्घ्यात् सर्पयामि ब्रह्मसोमाय नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमाय नमः गुलोपहार निवेदयामि ताम्बूलं समर्पयामि ब्रह्मसोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि प्रोक्ष यज्ञं देवतामृतयत्वन्नाकस्य पृष्ठयजमानोऽस्तु सप्तऋषीणाकं सुकृतां यत्र लोकसत्रयमग्नं यजमानं च देहि ॐ प्रोक्ष पात्रादादावमादाय पवित्रेस्तो वैष्णव्येस्तो यज्ञेस्तो वाजभूतेस्तो विष्णु मनसा भूतेस्तो यज्ञस्य पावनेस्तः दिवेत्वा अंतरिक्षायत्वा पृथिव्यैत्वा पोषायत्वा स्वाहा देवेभ्यः आदित्यव्यञ्जनमुसे पश्चिमतो विष्णोस्तो बोसे दक्षिणतो विष्णोस्तो बोसे उत्तरतो विष्णोस्तो बोसे प्राच्यां विष्णोस्तो बोसे श्रुतासे कृतासे द्विवासे दारुणासे विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापि नारायणमावाहयामि ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि ब्रह्मन् प्रणेष्यामि जमानवाचं गच्छ सोम प्रणेष्यामि जमानवाचं गच्छ प्रणयज्ञ देवता वृत्तयत्पन्नाकं सुकृतेजमानोऽस्तु सप्तऋषीणाकं सुकृतां यत्र लोक सत्रे मग्नं यजमानं च देहि ॐ प्रोक्ष पात्रादाधापमादाय सोभो जनत्को सभो जनत्को सब्जशन्तान्ति च पात्राणि देव यज्ञायि दक्षिणवणदो ब्राह्मेण तीर्थेन प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निसोममावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि वसूनावाहयामि रुद्राणावाहयामि अपोपस्पृश्य श्रीविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि अश्विनमावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि उपातिरिक्तमावाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आद्यभागे प्रजापतिष्ठनिर्वभामि इन्द्राजुष्ठनिर्वभामि अग्नेजुष्ठनिर्वभामि सोमाजुष्ठनिर्वभामि अग्निसोमाब्जुष्ठनिर्वभामि प्रजापतिष्ठनिर्वभामि ब्रह्मणेजुष्ठनिर्वभामि वसुभ्याजुष्ठनिर्वभामि रुद्रेभ्याजुष्ठनिर्वभामि अपोपस्पृश्य त्रिविष्णुवेजुष्ठनिर्वभामि बृहस्पतिजुष्ठनिर्वभामि मित्राजुष्ठनिर्वभामि वरुणाजुष्ठनिर्वभामि आदित्येभ्योजुष्ठनिर्वभामि असुभ्याजुष्ठनिर्वभामि पूष्णेजुष्ठनिर्वभामि कक्षाजुष्ठनिर्वभामि कक्षदेवतसोमाजुष्ठनिर्वभामि उपासज्ञाजुष्ठनिर्वभामि यज्ञदेवतेभ्यो देवेभ्यो जुष्ठनिर्वभामि सर्वदेवेभ्यो जुष्ठनिर्वभामि आद्यं च प्रतिष्ठयामि चरन्द्र प्रतिष्ठयामि अग्ने ज्योतिरसि समिति स्वाहा अमृतुणमसि वारुणमसि अन्तर्गतं रक्ष अन्तरित आराधयः प्रत्युष्टकं रक्ष प्रत्युष्ट आराधयः
शुक्वति स्वाहा पुनः त्वच्चिद्रेण पवित्रेण वस सूर्यस्य रश्मि विस्वाहा वाक्पति स्वाहा पुनः त्वच्चिद्रेण पवित्रेण वस सूर्यस्य रश्मि विस्वाहा देवस्वाहा पुनः त्वच्चिद्रेण पवित्रेण वस सूर्यस्य रश्मि विस्वाहा कलशं पूर्णासमिदो गृहीत्वा मूलाग्र्याकृतं परुषगित्वाब्जर्चा अक्षत आद्य चुरुभिः इंद्राय नमः अग्नये नमः यमाय नमः निरुते नमः वरुणाय नमः वाजवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सहोजसे नमः वज्राप्रवे नमः विसर्पणे नमः निर्जवासे नमः अग्निपुरुषाय नमः अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविध प्रसुभः ब्रह्मन् सोमन्मुद्दमादास्वा दस्वा समेत जस्वाहा आकार मुहूर्तत्व मुहूर्तोस्तु वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्याधीशानान्तम् इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्ने सोमाभ्यागु स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा वसुभ्य स्वाहा रुद्रेभ्य स्वाहा अपोपस्पृश्य श्रीविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्वभ्यागु स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवतोमाय स्वाहा उपासनज्ञाय स्वाहा यज्ञदेवेभ्यो देवेभ्यो स्वाहा सर्वदेवेभ्यो स्वाहा ओं भू स्वाहा ओं भुव स्वाहा ओं सुव स्वाहा ओं भूर्भुवस्सुव स्वाहा अतिथेन्वमग्गुस्ताः अनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवतविदप्रासामीः प्राणानायम्यास्यां श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकन्माङ्गोपासनाख्यो आकारान्ते सर्वदोष प्रायश्चित्तार्थम् अतो देवादिवशोऽहं घोष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवतविदप्रसुभः त्वं मतो देवावन्दनो यथा विष्णुर्विचक्रमे पृथिव्याः सप्तधाम विस्वाहा इदं विष्णुर्विचक्रमे त्रयदानतदेवदं समोढमस्य वागुं सुरे स्वाहा त्रेण पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णाकर्माणि पुष्कदयदा वृदानि पुष्पसे इन्द्रस्य युद्धस्तका स्वाहा तद्विष्णाः परमं पदकं ददा पक्ष्यन्ते शौर्यः दिवे वदक्षुराददग्गुस्वाहा तद्विप्राशो विपण्यवोजा कृवागं तस्यमिन्दते विष्णार्यत् परमं पदग्गुस्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं सुवस्वाहा ओं भूर्भुवस्सुवस्वाहा अततेन्वमग्गुस्ताः अनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवतविदप्रासामीः सरसोऽयं मम श्रमसंहारी सरसोऽयं मम श्रमसंहारी हरिरसमविहारी सतु सरसोऽयं मम श्रमसंहारी हरिरसमविहारी संशयातिशय संचारी दयानिभृततनुधारी संशयातिशय संचारी कया त्यजित विकारी
संहारी हरिरसम विहारी परामृत संपादी स्थिरानंद स्वेदी परामृत संपादी स्थिरानंद स्वेदी वरालाप विवादी श्री तिरुवेंकटगिरी दिव्य विनोदी हरिरसम विहारी सतु सरसोऽयं मम श्रम संहारी हरिरसम विहारी सतु सरसोऽयं मम श्रम संहारी हरिरसम विहारी जय गोविंद शरणं गोपाल शरणं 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 हेमाख्यातं प्रकृतिरुद्रं विद्युडोत्पत्तिपादं दिव्यानादं कुशलपरिषत्केतदन्तण्डवाणिं वेदारावं रुरमयमहं वाहडं दोष्कदुष्कं बिम्बेजन्तं विकनसमहं भ्रातवन्तं भजामि अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यात् परिमितशक्त्या प्रियमाणस्य महाजलोकस्य मध्ये परिभ्रममाणानामनेककोटिब्रह्माण्डानामेकतमे पृथिव्याप्ते जो वाजप्राकाशाहङ्कारमहदव्यक्ताख्य सप्तावरुणैरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराहकूर्मानन्ताष्ट दिग्गजो प्रतिष्ठितानाम् अतल वितल सुतल तल तल रसातल महातल पातालाख्य सप्तलोकानां मूर्धभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानामतो भागे महानालायमानस्य वनिराजस्य तेजस्य सहस्रफणाफणिमण्डलमण्डिते ऐरावतपुण्डरीकवामन कुमुदाञ्जनपुष्पदन्त सार्वभौम अष्टदिग्दण्डिशुण्डात् दण्डोद्दम्बिते अमरावते तेजोवते संयमन रक्षोवते सुन्दमते गन्धवत्यलकावते यशोवते त्वष्टदेवपुरे विराजिते इंद्राग्नियमनुर्जवरुणवायुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोकान् लोकान् चलबलहिते लवणेक्षुरासर्पिर्दक्षेणशुद्धोदकाख्य सप्तार्णपरिवृते जम्बूं प्लक्षकुचक्रौञ्च शाकसाल्मुपुष्कराख्य सत्मद्भेपदेपिते महेन्द्रमलयमदृक्ष्वचिन्त्यपारियात्राख्य सप्तकुलपर्वत विराजिते भारतगं पुरुष हरीलावृतभद्रास्वकेतुमाला हिरण्यकरमणकगुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे भरतखण्डे महातनौर्हाकार पञ्चाशत्कोटि योजन विस्तीर्ण भूमण्डले लक्षयोजन विस्तीर्ण जम्बूद्वीपे दण्डकारण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ती कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे कृष्णाकावेर्योर्मध्यप्रदेशे श्री आदिवराह क्षेत्रे वेङ्कटाचले सकल देवता सन्निधौ सकल जगत्त्रष्टुः प्रार्थयद्जीवन ब्राह्मणो द्वितीयपरार्थे प्रथमवर्षे प्रथमपक्षे प्रथमे हरि द्वितीयायामे हे जन्मनि च हे दक्षिणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु रहस्य प्रकाशे च आवृत्तनावृत्तमहापातकादि समस्तदुर्दक्षयार्थं ततपूर्वेषां दशापरेषां मद्वंश्याणां मातृवंश्याणां सर्वेषां पितॄणां च कुम्भीपाकलोपितधामातिकसङ्गातः कालसूत्राविदेभ्यो महाघोरेभ्यो नरकेभ्यः ऊर्ध्वैस्तुलैश्वर्यमण्डलपर्यन्तम् आमोद ब्रह्मोद संहोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्यमिति चतुर्विधमोक्षबलदित्यर्थम् श्रीलक्ष्मीनारायणप्रीत्यर्थम् भृगुमरीचत्रकस्य पादुभिः कोटिचातुर्लक्षप्रणानेन दिव्यवैदिकविधानेन
नानाविधशास्त्रोक्तमार्गेण वेदोक्तप्रकारेण विकनसोक्तप्रकारेण हेमाद्रकन्यादानफलावाप्त्यर्थं कन्यादानं कारिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणकगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रगदापद्माङ्कित कोटिसूर्यप्रकाशस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैकान्तभगवत्शास्त्रोक्तमार्गेण आङ्गीरथ भारस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य पञ्चविधव्योः प्रवर्तमानस्य परतद्विभवव्योऽन्तर्यामि अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गीरथ भारस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयोक्षातिवसाद् उत्पस्थितलयकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राय आङ्गीरथ भारस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य समस्तदेवतानिकुटमगुणमनगण विजृम्भित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशर्मणः पुत्राय आङ्गीरथ भारस्पत्य भारद्वाजत्रयारुषेय प्रवरान्वित भारद्वाजगोत्रोद्भवाय भक्तलोकपरिपालनाय किरीटहारकेयूर दिव्याभरणभूषिताय दिव्यकौस्तुभालङ्कृताय दिव्यपीताम्बरधराय दिव्यमाल्योर्शोभिताय प्रपन्नपारिजाताय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्यात्मकनित्ययौवन स्वभावलावण्यतेजो रत्नाकराय अखिलशाखाध्यायिनो अखिललोकपवित्रगोत्राय श्रवणनक्षत्रे मकररासो जाताय श्री श्रीनिवासस्वामी परब्रह्मणे वराय ऋग्यजश्यामादर्वण सकलवेदाध्यायिनी भार्गवत्यौनौप्नमान ऊर्ववैदल पञ्चारुषेय प्रवरान्वित भार्गवचगोत्रोद्भवी सर्वालङ्कारवते सुराङ्गना संसेवित पादारविन्दा श्रीमहाविष्णोः वक्षस्थलनिवासिनी आनन्दगुणात्मिका मूलप्रकृतिरूप उत्तरफल्गुणी नक्षत्रे कन्यारासो जाता इमां श्रीदेवी नाम्नीं कन्यां वृणीमहे वृणीत्वं दास्यामि। ऋग्यजश्यामादर्वण सकलवेदाध्यायिनीं काश्यपावत्सारणैर्ध्रुवत्रयारुषेय प्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवते सुराङ्गना संसेवित पादारविन्दा श्रीमहाविष्णोः अत्यन्तमनोहरी अत्यन्तसौन्दर्यवती रेवती नक्षत्रे मिनरासो जाता कश्यप प्रजापते सङ्कल्पतनया इमां भूदेवी नाम्नीं कन्यां वृणीमहे वृणीत्वं दास्यामि। कन्यां कनकसम्पन्नां कनकाभरणैर्युतां तास्यामिष्टवे तुभ्यं ब्रह्मलोकचिकीर्षयेत् कन्यां स्वलङ्कृतां साध्वीं सुशीलाय सुमेधसे इमां कन्यां प्रदास्यामि। प्रीणातु कमलावतिः कन्यादानमुहूर्तस्तु मुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु।
प्रजापतिस्त्वमगं राजानमसृजताम् तन्त्रजो वेदान्यदृध्यन्ताम् तान् हस्ते कुरुता अतः सीता सावित्री श्रीदेव्यै नमः माङ्गल्यधारणं करोमि। प्रजापतिस्त्वमगं राजानमसृजताम् तन्त्रजो वेदान्यदृध्यन्ताम् तान् हस्ते कुरुता अतः सीता सावित्री भूदेव्यै नमः माङ्गल्यधारणं करोमि। माङ्गल्यधारणमुहूर्तस्तु मुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु। ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీ వేళ అట్టే లక్ష్మీనారాయణ యోగము. ఎట్టుగూడె పెండ్లి యోగమిద్దరికి నీ వేళ అట్టే లక్ష్మీనారాయణ యోగము. అట్టే లక్ష్మీనారాయణ యోగము. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. నెలత కమలవాసి నీవు కమలాక్షుడవు పొలతికి నీకు గూడె పొంతనాలు. వలుద చక్రవాకాలు వనితకు చాలు. వలుద చక్రవాకాలు వనితకు చాలు. నీవు ఎలమి చక్రాయుధుడవు ఇద్దరికి తగును. ఎలమి చక్రాయుధుడవు ఇద్దరికి తగును. यजमानो हविर्भिः अहेड मानवरणपोद्रशकं समानाय प्रमोषे स्वाहा त्वन्नो अग्नेवरणश्च विद्वान् देवस्य हेड वजा च ज्येष्ठाः यदष्टोमन्हितमसोऽसु जानो विश्वान् द्वेषकं सुप्रमद्गस्म स्वाहा सत्वन्नो अग्ने वमोपबोधेन यदष्टो विस्यापचतोऽभ्यष्टौ अवजक्ष्मणो व्रीणिभेडकं सुभजानय दुस्वाहा त्वमग्ने अजासन्यजासन् यदः अजासन् हव्यमोहिषजानो देहवेक्षतगुस्वाहा चित्तं च स्वाहा चित्तिश्च स्वाहा आकूतं च स्वाहा आकूतिश्च स्वाहा विज्ञातं च स्वाहा विज्ञानं च स्वाहा मनश्च स्वाहा चक्वरेश्च स्वाहा पूर्णमादश्च स्वाहा ओं भूस्वाहा ओं भवस्वाहा ओं शुभस्वाहा ओं भूर्भुवस्वाहा अतदेन्वमग्गुस्ताः हनुमदेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवतविदप्रासामि प्राणानायं यास्यां तु श्रीनिवासस्वामिनः विमाग्गोचकर्माङ्गोपासनाख्यो लाजहोमं करिष्ये दतेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवतविदप्रसुवा इमान् लाजानमित्यभिगार्य इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्निरनुमञ्जताम् यन्नाद्रुवब्रूतेऽग्न्यो लाजानावपन्ति दीर्घाजरस्तु मे पतिरेदन्ताम् ज्ञातजो मम स्वाहा
माम्लाजानावपामि समृद्ध्यकरणान् मम तुभ्यं च संवदनात् तदग्निरनुमञ्जताम् यन्नाद्रुपब्रूतेऽग्न्यो लाजानावपन्ति दीर्घादरस्व मे पतिरेदन्ता ज्ञातजो मम स्वाहा इमां लाजानावपामि समृद्ध्यकरणान् मम तुभ्यं च संवदनात् तदग्निरनुमञ्जताम् यन्नाद्रुपब्रूतेऽग्न्यो लाजानावपन्ति दीर्घायुरस्तु मे पतिरेदन्ताम् ज्ञातयो मम स्वाहा ओम भूस्वः ओम भवस्वः ओम सुभस्वः ओम भूर्भुवस्वः अदतेन्वमग्गुस्ताः अनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवदविदप्रासामीः प्राणानायं यास्यां श्रीनिवासस्वामिनः विवाक्योत्सकर्मा गोपासनाख्यो स्रोतोज प्रायश्चित्तार्थं मुदो देवादिविष्णुहं घोष्ये अदतेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवदविदप्रसुव ओम मदो देवावन्तराय द्वाविट्टर्वजक्रमे पृथिव्या सप्तधाम विस्वाह इदं विष्टर्वचक्रमे त्रयधानतदेपदं समोढमच्च भागं त्रयः स्वाहा त्रीणि पदा विचक्रमे विष्टर्गोपादाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पुष्पतेदो वृदानि पुष्पसे इन्द्रस्य युद्धस्य स्वाहा तद्विष्णोः परमं पदकं ददा विष्णन्ति शूरयः दिवे वचक्षुरादग्गुस्वाहा तद्विप्राशो पञ्चमो जाग्रवाकं दस्कमिन्दते विष्णोर्यत्परं पदग्गुस्वाहा ओं भूस्वाहा ओं भवत्स्वाहा ओं सुभस्वाहा ओं भूर्भुवस्वाहा अदतेन्वमग्गुस्ताः हनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवदविदप्रासामीः प्राणानायं च अस्यां तपसो श्री श्रीनिवासस्वामिनः विवाक्योत्सकर्मा गोपासनाख्यो उपरिष्टादन्त होमं करिष्ये दितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवदविदप्रसुव यतस्य कर्मणोत्तरेण चं यद्वान्योर्मिहाकरम् अग्नेश्वद्विचकुद्विद्वान्तर्भगवत्सकुतं करोतु स्वाहा अग्नये सुष्टहुताहुतेनां कामानाकुञ्जमध्ये त्रये स्वाहा अग्नेय स्वाहा अग्नेनादाय स्वाहा अग्नेनपतये स्वाहा प्रजापतये स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं दैवतममुष्मै स्वाहा अग्नये सुष्टकृतये स्वाहा वास्तुपदये नमो वास्तुपदये स्वाहा इन्म आत्माभूतग्निस्तत्पुनरागा जातवेदावचर्षणे स्वाहा पुनरग्निश्चक्षुरदात् पुनरेन्द्रो बृहस्पतिः पुनर्वेव शुमायिमां चक्षुरादित्यमक्षो स्वाहा इष्टेभ्य स्वाहा वषडनिष्टेभ्य स्वाहा भेजुरुद्यै स्वाहा निष्कृत्यै स्वाहा दौराद्यै स्वाहा दैवीभ्य स्वाहा तनूभ्य स्वाहा अभ्य स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा येदोष्येदधीमहि स्वाहा समिदसे तेजोसे तेजोमयदे स्वाहा जमस्कदेमहि मृत्योर्मभाहि स्वाहा सोमस्य देमहि चित्तमे भाहि स्वाहा सूर्यस्य देमहि चक्षुर्मे भाहि स्वाहा वायोर्देमहि प्राणान्मे भाहि स्वाहा ब्रह्मणो देमहि बुद्धमे भाहि स्वाहा सप्तदे अग्ने सप्त सप्त जिह्वा सप्तर्षय सप्तधाम प्रियाणि सप्तहोत्रा तत्पदात्वा सप्तजानिर्रार्पणत्वा कृतेन स्वाहा अग्निर्भक्तः स्वाहा वेदर्भक्तः स्वाहा जोर्भक्तः स्वाहा पृथ्वे भक्तः स्वाहा अग्निर्जीर्णं वेदिर्जीर्णं ज्योर्जीर्णं पृथ्वे जीर्णं वोषधस्मदान्तर्वाप्तरस्य देवजीर्णः स्वाहा ऋतदान विद्वानट्टप्रदेन पूर्णमाहुतिञ्जहोमि मनसा प्रजापतये स्वाहा आद्यदेशम् इन्द्राय स्वाहा अग्निस्तृप्यतो वेदस्तृप्यतो ज्योस्तृप्यतो मृदेस्तृप्यतो ब्रह्माद्यास्तृप्यन्ताम् अदतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवदविदप्रासामीः आवाहिक देवताभ्युन्मदात्मदास्तनमृष्टापजामि पवित्रमच पवित्रं मे पूजा स्वाहा सर्वं मे पूजा स्वाहा
सर्वान् परितमोह्याग्रन्थिं विसृज्य अभ्यः प्रोक्ष आत्मा यन्तामिति जुहोते आप्यायन्तामापवोचदयोसमितां प्रदस्वततो न वृष्टिमेर यस्वाहा शुद्ध्यन्तान् देवसदनं शुद्ध्यन्तान् देवसदनं भूतिस्मातेर्लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निर्मार्दयोर्भूतिः आदित्यः सोमो नमः भूतिस्मातेर्लभते नित्यकं सर्वयज्ञकृतं भवेत् अग्निर्मारुतयोर्भूतिः आदित्यः सोमो नमः त्रयायुषं जमदग्ने कश्यपस्य त्रयायुषं यद्धेवानां त्रयायुषं तन्मे अस्तत्रयायुषं दीर्घायुत्वाज बलाज सताज सदन्तवट्टशे त्रयायुषम् आभोजिट्टामयोपवस्थानवोर्जे ददातन महेरणाय दिग्दुषेजोपत्सवदमोरदत्तस्य वाजगदेनः उषदेव मातरः तस्मारङ्गमामभोजस्य क्षजाय जन्मद आपो जनयदाजनः अन्तर्हेनं क्रियासेनं भक्तिहीनं कृतासनायत्कृतन्तमया देवा परमोन्नतमय प्रायश्चित्तानि शेषान् होमकर्माण्यमाणवै तानि जयजानि जयजना श्रीकृष्ण स्मरणं पदङ्गाय नवजामनसेन्द्रैव बुद्धात्मना वा प्रकृते समावात् करोमि यद् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि अग्निपुरुषाय नमः ब्रह्मणे नमः सोमाय नमः दासुपदास्थानप्रतिष्ठापयामि अग्निपुरुषाय नमः कुलोपहारं निवेदयामि आज्योपहारं समर्पयामि आदित्यमुपगच्छ तत्स ब्रह्मार्पितमस्तु सर्वं श्री भूमिनीला श्री श्रीनिवासार्पितमस्तु
తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు కుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి